कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं स्वाहा सत्यं वच्मि स्वाहा अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोदानमवशिष्कम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवतोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि सुमन्तात् स्वाहा चिन्मयः त्वमानन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दाकृतियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि स्वाहा सर्वं जगति तन्त्वतो जायते सर्वं जगति तन्त्वत्तस्तिष्ठति सर्वं जगति तन्त्वयलयमेष्यति सर्वं जगति तन्त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि स्वाहा त्रयालीदः वन्देहत्रयालीदः गङ्गात्रयालीदः त्वं मूलाधारे स्थितो नित्यं स्वाहा वाञ्योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं